रोगाणशेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताया श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता या श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाणशेषः नपहंसितुष्टा हृष्टातु कामान् सकलानपिष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता या श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानपीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रुगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानपीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता श्रयतां प्रयान्ति रोगाणशेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाण शेषा नपहंसितुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता या श्रयतां प्रयान्ति रोगाण शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाणशेषाः नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाणशेषाः नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाणशेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताया श्रयतां प्रयान्ति रोगाण शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाणशेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता या श्रयतां प्रयान्ति रोगाणशेषाः नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाणशेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाणशेषाः नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितायां श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाण शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितायां श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता श्रयतां प्रयान्ति रोगाणशेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानपीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता या श्रयतां प्रयान्ति रोगान् शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नां त्वामाश्रिता श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां श्रयतां प्रयान्ति रोगाणशेषा नपहंसितुष्टा रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता त्वामा या श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां त्वामा न विपन्नाराणां त्वामाश्रिताय त्वामा श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानपीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता या श्रयतां प्रयान्ति रोगान् शेषा नपहंसितुष्टा हृष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिता श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता श्रयतां प्रयान्ति रोगाणशेषः नपहंसितुष्टा हृष्टातु कामां सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताया श्रयतां प्रयान्ति रोगाणशेषाः नपहंसितुष्टा हृष्टातु कामान् सकलानपीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगा न शेषा नपहंसितुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति रोगाणशेषा नपहंसितुष्टा रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता या श्रयतां प्रयान्ति रोगा न शेषा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नाराणां त्वामाश्रिताय त्वामा त्वामा श्रयतां प्रयां दे रुगा न शेषा नपहंसितुष्टा हृष्टा तु कामान् सकलानपीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता श्रयतां प्रयां